श्रीगायत्र्यक्षरवल्लीस्तोत्रं तत्कारं चम्पकं पीतं ब्रह्मविष्णुशिवात्मकं शान्तं पद्मासनारूढं ध्याये स्वस्थानसंस्थितं सकारं चिन्तये अतसि पुष्पसन्निभं पद्ममध्यस्थितं काम्यम् उपपातकनाशनम् विकारं कपिलं चिन्त्यं कमलासनसंस्थितम् ध्याये चातं द्विजश्रेष्ठो महापातकनाशनं तुकारं चिन्तयेत् प्राज्ञा इन्द्रनीलसमप्रभं निर्दहेत् सर्वदुःखस्तु गृहरोगसमुद्भवम् वकारं वह्निदीप्ताभं चिन्तयित्वा विचक्षणः भ्रूणहत्याकृतं पापं तक्षणा देवनाशयेत् रेकारं विमलं ध्यायेच्छुद्धस्फटिकसन्निभं पापं नश्यति तक्षिप्रामगम्यागमनोद्भवम् निकारं चिन्तयेद्योगी विद्युद्मल्लिसमप्रभम् अभक्ष्यभक्षचं पापं तक्षणादिवनस्यति यंकारं तारकावर्णमिन्दुशेखरभूषितं योगिनां वरदं ध्यायेद्ब्रह्महत्यागनाशनम् ठकारं कृष्णवर्णं तु नीलमेघसमप्रभं ज्ञात्वा पापं नाशयति द्विजः गोकारं रक्तवर्णं तु कमलासनसंस्थितं तं गोहत्याकृतं पापं नाशये विचिन्तयन् देकारं मकरस्यामं कमलासनसंस्थितं चिन्तये सततं योगी श्रीहत्यादहनं परं वकारं शुक्लवर्णं तु पुष्पसमप्रभं गुरुहत्या कृतं पापं ज्ञात्वा दहति दक्षिणात् यकारं च तदा पीतं सुवर्णसदृशप्रभम् मनसा चिन्तितं पापं यात्वादहति दहति निश्चयं धिकारं चिन्तयेच्छुभ्रं कुन्दपुष्पसमप्रभं पितृमातृवधात् पापान्मुच्यते नात्र संशयः मकारं पद्मरागाभां चिन्तयेद्दीपतेजसं पूर्वजन्मार्जितं पापं दक्षणादिवनस्यति हिकारं शङ्कवर्णं च पूर्णचन्द्रसमप्रभम् अशेषपापदहनं ध्याये नित्यं विचक्षणः धिकारं पाण्डुरं ध्यायेत् पद्मस्योपरि संस्थितं प्रतिग्रहकृतं पापं दक्षणादेव नश्यति योकारं रक्तवर्णं तु इन्द्रगोपसमप्रभं ध्यात्वा प्राणिवधं पापं दहत्यग्निरिवेन्धनम् द्वितीयच्छैवयः प्रोक्तो योकारो रक्तसन्निभः निर्दहेत् सर्वपापानि नान्यैः पापैश्च लिप्यते नकारं तु मुखं पूर्वामादित्योदयसन्निभं सकृत्यात्वाद्विजश्रेष्ठा स गच्छेदैश्वरं परम् नीलोत्पलदलस्यामं प्रकारं दक्षिणाननं सकृध्यत्वाद् बिजश्रेष्ठा स पदं श्वेतवर्णं तु तत्पीतं चौकार्यं पश्चिमाननं सकृध्यत्वाद् बिजश्रेष्टा रुद्रेण सह मोदते शुक्लवर्णेन्दुसङ्काशं दकारं चोत्तराननं सकृद्यात्वाद्विजश्रेष्ठा स गच्छेत् ब्रह्मणः पदं यत्कारस्तु शिरः प्रोक्ताश्चतुर्थवदनप्रभः प्रत्यक्षफलदो ब्रह्मा विष्णुरुद्रात्मकस्मृतः एवं ज्ञात्वा तु मेधावीजपं होमं करोति यः न भवेत्पातकं तस्या अमृतं किं न विद्यते साक्षाद्भवत्यसौब्रह्मा स्वयं भोः परमेश्वरः इति श्रीगायत्यक्षरवल्लीस्तोत्रं सम्पूर्णम्